अथ पञ्चमाध्यायः सूत उवाच अथ तं सुखमासीन उपासीनं बृहच्छ्रवाः देवर्षि प्राह विप्रर्षिं वीणापाणि स्मयन्निव नारद उवाच पाराशर्य महाभाग भवत कच्चिदात्मना परितुष्यति शरीर आत्मा मानस एव वा जिज्ञासितं सुसंपन्नम् अपि ते महदद्भुतम् कृतवान् भारतं यस्त्वं सर्वार्थपरिबृंहितं जिज्ञासितमधीतं च यत्तद्ब्रह्म सनातनम् अथापि शोचस्यात्मानम् अकृतार्थ इव प्रभो व्यास उवाच अस्त्येव मे सर्वमिदं त्वयोक्तं तथापि नात्मा परितुष्यते मे तन्मूलमव्यक्तमगाधबोधं प्रचामहे त्वात्मभवात्मभूतम् स वै भवान् वेदसमस्तगुह्यम् उपासितो यत्पुरुषपुराणः परावरेषो मनसैव विश्वं सृजत्यवत्यत्ते गुणैरसङ्गः त्वं पर्यटन्नर्क इव त्रिलोके अन्तश्चरो वायोरिवात्मसाक्षी परावरे ब्रह्मणे धर्मतो व्रतैः स्नातस्य मे न्यूनमलं विचक्ष्व श्रीनारद उवाच भवतानोदितप्रायं यशो भगवतो मलं येनैवासो न तुष्येत मन्ये तद्दर्शनं खिलम् यथा धर्मार्दयश्चार्था मुनिवर्याणुकीर्तिताः न तथा वासुदेवस्य महिमायनुवर्णितः न यद्वचश्चित्रपदं हरेर्यशो जगत्पवित्रं प्रगृणीत गर्हि चेत् तद्वायसं तीर्थमुशन्ति मानसा न यत्र हंसा निरमन्त्युशिक्षयाः तद्वाग्विसर्गो जनताग्विप्लवो यस्मिन् प्रतिश्लोकमबद्धवत्यपि नामान्यनन्तस्य यशोऽङ्कितानि यत् शृण्वन्ति गायन्ति गृणन्ति साधवः नैष्कर्म्यमप्यच्युतभाववर्जितं न शोभते ज्ञानमलं निरञ्जनं कुतः पुनः शश्वतभद्रमीश्वरे न चार्पितं कर्म यदप्यकारणम् अथो महाभाग भवान भोगधृक् शुचिश्रवा सत्यरतो धृतव्रतः उरुक्रमस्याखिल बन्धमुक्तये समाधिनानुस्मर तद्विचेष्टितम् ततोऽन्यथा किञ्चन तद्विवक्षतः पृथग्दृशस्त
तत्कृत रूपनाम विहि न कुत्रचित् क्वापि च दुस्थिता मतेर् लभेत वाताहतनोरिवास्पदम् जुगुप्सितं धर्म कृतेनुशासतः स्वभावरक्तस्य महान् व्यतिक्रमः तद्वाक्यतो धर्म इतितरस्थितो न मन्यते तस्य निवारणं जनः विचक्षणोऽस्यार्हति वेदितुं विभोर् अनन्तपारस्य निवृत्तितः सुखम् प्रवर्तमानस्य गुणैरनात्मनस्ततो भवान् दर्शय चेष्टितं विभोः त्यक्त्वा स्वधर्मं चरणाम्बुजं हरेर्भजन्नपक्वोत पतेत्ततो यदि यत्र क्व वा भद्रमभूदमुष्य किम् को वार्त आप्तो भजतां स्वधर्मतः तस्यैव हेतो प्रयतेत कोविदो न लभ्यते यद्भ्रमतामुपर्यदा तल्लभ्यते दुःखवदन्यतः सुखम् कालेन सर्वत्र गभीररम्भसा न वै जनो जातो कथञ्चनाव्रजेन् मुकुन्दसेव्यन्यवदङ्गसंस्मृतिम् स्मरन्मुकुन्दाङ्घ्रयुयुबहुगणं स्मरन्मुकुन्दाङ्घ्रियुयुपगुहनं पुनर्विहातुमिच्छिन्न रसग्रहो यतः इदं हि विश्वं भगवानिवेतरो यतो जगस्थाननिरोधसम्भवाः तद्धि स्वयं वेद भवांस्तथापि वै प्रादेशमात्रं भवतः प्रदर्शितम् त्वमात्मनात्मानमवेह्य मोघधृक् परस्य पुंस परमात्मनकलाम् अजं प्रजातं जगतः शिवायतन् महानुभावाप्युदयोधिगण्यताम् इदं हि पुंसस्तपसः श्रुतस्य वा विष्टस्य सूक्तस्य च बुद्धिदत्तयोः अवेच्युतोऽर्थकविभिर्निरूपितो यदुत्तमश्लोकगुणानुवर्णनं अहं पुरातीत भवे भवं मुने दास्यास्तु कस्याश्चन वेदवादिनां निरूपितो बालक एव योगिनां शुश्रूषणे प्रावृषे निर्विवक्षताम् ते मय्यपेताखिल चापलेर्भके दान्ते धृतक्रीडनकेऽनुवर्तिनि चक्रुकृपां यद्यपि तुल्यदर्शनाः शुश्रूषमाणे मुनयोऽल्पभाषिनी उच्चिष्टलेपाननुमोदितो द्विजैः सकृत्स्मभुञ्चेस्तदपास्तकिल्बिषः एवं प्रवृत्तस्य विशुद्धचेतसस्तद्धर्म एवात्मरुचिप्रजायते
तत्रान्वहं कृष्णकथा प्रगायता मनुग्रहेणाश्रुणभं मनोहराः ताश्रद्धया मेणुपदं विशृण्वतः प्रियश्रवस्यङ्गममाभवद्रुचिः तस्मिंस्तदा लब्धरुचेर्महामुने प्रियश्रवस्य स्खलितामतिर्मम ययाहमेतत्सदसत्स्वमायया पश्ये मयि ब्रह्मणि कल्पितं परे इत्थं शरत्प्रावृषे कावृतूहरेर्विशृण्वतो मेनुसभं यशोमलम् सङ्कीर्त्यमाणं मुनिभिर्महात्मभिर्भक्तिप्रवृत्तात्मरजस्तमोपहा तस्यैवं मेनुरक्तस्य प्रश्रितस्य हतेन सह श्रद्धधानस्य बालस्य दान्तस्यानुच्चरस्य च ज्ञानं गुह्यतमं यत्तत् साक्षात् भगवतोदितम् अन्ववोचन् गमिष्यन्तः कृपया दीनवत्सलाः येनैवाहं भगवतो वासुदेवस्य वेधसः मायानुभावमविदं येन गच्छन्ति तत्पदम् एतत्संसूचितं ब्रह्मं स्थापत्रयचिकित्सितं यदीश्वरे भगवते कर्म ब्रह्मणि भावितम् आमयो यश्च भूतानां जायते येन सुव्रत तदेव ह्यामयं द्रव्यं न पुनाति चिकित्सितम् एवं ऋणां क्रियायोगः सर्वे संश्रुतिहेतवः तयैवात्मविनाशाय कल्पन्ते कल्पिता परे यदत्र क्रियते कर्म भगवत्परितोषणं ज्ञानं यत्तदधीनं हि भक्तियोगसमन्वितम् कुर्वाणा यत्र कर्माणि भगवच्चक्षया सकृत् कुर्वाणा यत्र कर्माणि भगवच्चक्षया सकृत् घृणन्ति गुणनामानि कृष्णस्यानुस्मरन्ति च नमो भगवते तुभ्यं वासुदेवाय धीमहि प्रद्युम्नाय निरुद्धाय नमः संकर्षणाय च इति मोत्यभिधानेन मन्त्रमूर्तिममूर्तिकं यजते यज्ञपुरुषं स सम्यग्दर्शन पुमान् इमं स्वनिगमं ब्रह्मन्न वेत्यमदनुष्ठितम् अदान्मे ज्ञानमैश्वर्यं स्वस्मिन् भावं च केशवः त्वमप्यदभ्रश्रुतविश्रुतं विभोः समाप्यते तेन येन विदाम्बुभुप्सितम् आख्याहि दुःखैर्मुहुरर्दितात्मनां सङ्क्लेशनिर्वाणमुषन्ति नान्यथा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे व्यासनारदसंवादे पञ्चमोऽध्यायः